आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदनयरस्ते स्वाहा इदं वस्तु नाथाय इरन्नमः ॐ धाता धुरस्तार्यमुरज्जहार शक्रप्रविर्वां प्ररिशस्रदस्रः तमेवं विर्वाणमृत इह भवति नान्यः पन्थः अयनाय विद्यते स्वाहा इदं वस्तु नाथाय इरन्नमः ॐ यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यसन् सेहनकं महिमानः सचन्ते यत्र पूर्वे सान्यासन्ति देवाः स्वाहा इदं वस्तु नाथाय इदं नमः ॐ भूर्स्वाहा इदं विष्णवे नमः ॐ भुवः स्वाहा इदमच्युताय इदं नमः ॐ स्वः स्वाहा इदं नारायणाय इदं नमः ॐ भूर्भुवः स्वः स्वाहा इदमनन्ताय इदं नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जानवेरमावः स्वाहा इदं श्रियाय इदं नमः ॐ ताम् आवह जानवेर लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानः स्वाहा इदं श्रियाय इदं नमः ॐ अश्वपूर्वामृतमभ्यं हस्तिनारप्रबोधिनीं श्रियं देवीम् उपह्वये श्रीर्मादेवी जुषतां स्वाहा इदं श्रियाय इदं नमः ॐ हं श्रोष्मिदां हिरण्यप्राकारम् आर्द्रां ज्वलन्तीं दीप्तां धर्मयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वये श्रियां स्वाहा इदं श्रियाय इदं नमः ॐ चन्द्रां प्रभासाय शशाज्वलन्